सवितुस्तत्तत्सवितुर्वरेण्यं वरेण्यगुं सवितुस्तत्तत्सवितुर्वरेण्यं सवितुर्वरेण्यं वरेण्यगुं सवितुः भर्गो भर्गो वरेण्यगुं सवितुर्वरेण्यं भर्गः वरेण्यं भर्गो भर्गो वरेण्यं भर्गो देवस्य भर्गो वरेण्यं भर्गो देवस्य भर्गो देवस्य धीमहि देवस्य भर्गो देवस्य धीमहि देवस्य धीमहि धीमहीति धीमहि धियो यो नो यो नः यो नो यो न प्रचोदयात् नो यो न प्रचोदयात् न प्रचोदयात् नो न प्रचोदयादिति प्रचोदयात् गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः ताम् अग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीगुम् शरणमहम् प्रपद्ये सुतरसितरसे नमः अग्ने त्वम् पारयानव्यो अस्मान् स्वस्ति विरति दुर्गाणि विश्वा पूष पृथ्वी बहुला न उर्वे भवातोकायतनयाय शय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुम् न नावा दुरितादिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् बोध्यविता तनूनाम् कृतनाजितगुम् सहमानमुग्रमग्निगुम् भुवेम परमात् सदस्तात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमीड्यो अध्वरेषु सना च होता नव्यश्च सत्सि स्वाम् चाग्ने तनुवम् पिप्रयस्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तम् तवेन्द्र विष्णोरनुसञ्चरेम नागस्य पृष्ठमभिसंवसानो वैष्णवीम् लोक इहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात् शान्ति शान्ति शान्तिः अहं रुद्रेभिर्वसुभिश्चराम्यहमादित्ये ऋतविश्वदेवैः अहं मित्रावरुणो भाविवर्म्यहमिन्द्राग्नि अहमश्विनो भा अहं सोमावाहनसं बिभर्म्यहं त्वष्टारमुतभूषणं भगम् अहं ददामि द्रवीणं भविष्मादे सुप्रा
राष्ट्रे सङ्गमानि वसूनां चिकीदुषे प्रथमा यज्ञानां तामा देवाभ्यददुः पुरुत्रा भूरिष्ठात्र भूर्या वेशयन्ते मयासो अन्नामत्तियो विपश्यति यः प्राणीदियैं शृणोत्युक्तम् अमन्दवोमान्त उपक्षीयन्ते श्रुतिश्रोतश्रद्धिवन्ते वदामि अहमेव स्वयमिदं वदामि दुष्टम् देवेभिरुतमानुषेभिः यं कामयेदं तामुग्रं गृह्णोमि तं ब्रह्माणं तमृषिं तं सोमेधाम् अहं रुद्राय धनुरातनोमि ब्रह्मद्विषेशरवे हन्तवाओ अहं जनाय समदं कृणोम्यहं द्यावा पृथिवे आविवेश अहं सोवे पितरामस्य मूर्धन्मम योनिरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वोतामोऽन्यामश्मनोपस्पृशामि अहमेव वाता इव प्रवाम्यारभामाण भुवनानि विश्वा परो दिवा पर एन पृथिव्यै तावदेवहिना सम्बभूव शान्ति शान्ति शान्तिः हरिणीं सुवर्णरजतस्रजाम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं विन्देयं गामश्वं पुरुषाणम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीम् श्रियं देवीमुपक्वये श्रीर्मा देवेजुषताम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्ते तृप्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् ददातु मे च्युत्पिपासामलाम् ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वानिर्नुद मे गृहात्
गन्धद्वाराम् दुरादर्शान् नित्यपुष्टाङ्गरीषिणी ईश्वरीगुम् सर्वभूतानाम् तामिहोपह्वये श्रियम् मनसः काममाकोतिम् वाचः सत्यमशीमहे पशूनाम् रूपमन्नस्य महिष्ये श्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिनी आपसृजन्तु स्निग्धानि जिक्लीतवत मे गृहे निजदेवीम् मातरम् श्रियम् वासय मे कुले आर्द्राम् पुष्करिणीम् पुष्टिम् पिङ्गलाम् पद्ममालिनीम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः आर्द्राम् यक्करिणीम् यष्टिम् सुवर्णाम् हेममालिनीम् सूर्याम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् प्रभूतम् गावो दास्योश्वान् विन्देयम् पुरुषानहम् यः शुचिप्रयतो भूत्वा जुहुयादाज्वमन्वहम् श्रियः पञ्चदशच्चम् च श्रीकामः सततम् जपेत् पद्मानने पद्म ऊरो पद्माक्षे पद्मसम्भवे त्वम् माम् भजस्व पद्माक्षीम् येन सौख्यम् लभाम्यहम् अश्वदायी गोदायि धनदायि महाधने धनम् मे जुषताम् देवी सर्वकामाश्च देहि मे पुत्रपौत्रधनम् धान्यम् हस्त्यश्वादिगवेरथम् प्रजानाम् भवसि माता आयुष्मन्दम् करोतु माम् धनमग्निर्धनम् वायुर्धनम् सूर्यो धनम् वसुः धनमिन्द्रो बृहस्पतिर्वरुणम् धनमश्नुते वैनतेय सोमम् पिबतु वृत्रः सोमम् धनस्य सोमिनो मह्यम् ददातु सोमिना न क्रोधो न च मात्सर्यम् न लोभो नाशुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् श्रीसूक्तम् जपेत् सदा वर्षन्तु देवि भावरे दिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यमब्रह्मद्विषो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मम् मयि सन्निधस्व या सा पद्मासनस्था विपुलकटितटे पद्मपत्रायताक्षी गम्भीरावर्धनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणगजितैः स्नापिता हेमकुम्भैः नित्यम् सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीम् क्षीरसमुद्रराजतनयाम् श्रीरङ्गधामेश्वरीम् दासीभूतसमस्तदेववनिताम् लोकैकदीपाम् कुराम्
श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधराम् त्वाम् त्रैलोक्यकुटुम्बिनीम् सरसिजाम् वन्दे मुकुन्दप्रियाम् सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपाशमभीतिमुद्राम् करैर्वहन्तीम् कमलासनस्ताम् बालार्ककोटिप्रतिभाम् त्रिनेत्राम् वदेऽहमम्बाम् जगदीश्वरीम् त्वाम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् महिमयि मेधाम् महिमयि मेधाम् महिमयि मेधाम् मयि मेधाम् महिमयि मेधाम् मेधाम् मयि प्रजाम् प्रजाम् मयि मेधाम् मेधाम् मयि प्रजाम् मयि प्रजाम् प्रजाम् महिमयि प्रजाम् महिमयि प्रजाम् महिमयि प्रजाम् मयि प्रजाम् महिमयि प्रजाम् प्रजाम् मयि अग्निरग्निर्मयि प्रजाम् प्रजाम् मयि अग्निः प्रजामिति प्रजाम् मयि अग्निरग्निर्मयि मयि अग्निस्तेजस्तेजोऽग्निर्मयि मयि अग्निस्तेजः अग्निस्तेजस्तेजोऽग्निरग्निस्तेजो दधातु दधातु तेजोऽग्निरग्निस्तेजो दधातु तेजो दधातु दधातु तेजस्तेजो दधातु मयि मयि दधातु तेजस्तेजो दधातु मयि दधातु मयि मयि दधातु दधातु मयि मेधाम् मेधाम् मयि दधातु दधातु मयि मेधाम् मयि मेधाम् मेधाम् मयि मयि मेधाम् मयि मयि मेधाम् मयि मयि मेधाम् मयि मेधाम् मयि मयि मेधाम् मेधाम् मयि प्रजाम् प्रजाम् मयि मेधाम् मेधाम् मयि प्रजाम् मयि प्रजाम् प्रजाम् मयि मयि प्रजाम् मयि मयि प्रजाम् मयि मयि प्रजाम् मयि प्रजाम् मयि मयि प्रजाम् प्रजाम् मयि इन्द्र इन्द्रो मयि प्रजाम् प्रजाम् मयि इन्द्रः प्रजामिति प्रजाम् मयि इन्द्र इन्द्रो मयि मयि इन्द्र इन्द्रियमिन्द्रियमिन्द्रो मयि मयि इन्द्र इन्द्रियम् इन्द्र इन्द्रियमिन्द्रियमिन्द्र इन्द्र इन्द्रियम् दधातु दधात्विन्द्रियमिन्द्र इन्द्र इन्द्रियम् दधातु इन्द्रियम् दधातु दधात्विन्द्रियमिन्द्रियम् दधातु मयि मयि दधात्विन्द्रियमिन्द्रियम् दधातु मयि दधातु मयि मयि दधातु दधातु मयि मेधाम् मेधाम् मयि दधातु दधातु मयि मेधाम् मयि मेधाम् मेधाम् मयि मयि मेधाम् मयि मयि मेधाम् मयि मयि मेधाम् मयि मेधाम् मयि मयि मेधाम् मेधाम् मयि प्रजाम् प्रजाम् मयि मेधाम् मेधाम् मयि प्रजाम् मयि प्रजाम् प्रजाम् मयि मयि प्रजाम् मयि मयि प्रजाम् मयि मयि प्रजाम् मयि प्रजाम् मयि मयि प्रजाम् प्रजाम् मयि सूर्यः सूर्यो मयि प्रजाम् प्रजाम् मयि सूर्यः मयामिति प्रजा
सूर्यः सूर्यो मयि मयि सूर्यो भ्राजो भ्राजः सूर्यो मयि मयि सूर्यो भ्राजः सूर्यो भ्राजो भ्राजः सूर्यः सूर्यो भ्राजो दधातु दधातु भ्राजः सूर्यः सूर्यो भ्राजो दधातु भ्राजो दधातु दधातु भ्राजो भ्राजो दधातु दधात्विति दधातु ॐ शान्ति शान्ति शान्तिः ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्